हरिः ॐ अथ श्रीविठ्ठलष्टोत्तरशतनामस्तोत्रम् श्रुत्वा सहस्रनामं तु विठ्ठलस्य गुणान्वितं पार्वती परिपप्रच्छ शङ्करं लोकशङ्करं। पार्वत्युवाच देवदेव महादेव देवानुग्रहविग्रह अष्टोत्तरशतं नाम तस्य देवस्य मे वद। जनकलिमलादिग्धो लसकामाविलोजडः पाठाद्यस्य सकृद्वापि सौशील्यादिरतो भवेत् तदहं श्रोतुमिच्छामि तवाज्ञानं न विद्यते। श्रीसुत उवाच इत्युक्तो भार्यया शम्भो संस्मरन् पुरुषोत्तमं कटिस्थितं करद्वन्द्वं जगान्नगपुत्रिकां। श्रीशङ्कर उवाच देवी लोकोपकाराय कृतप्रश्नत्वया नगे हिताय सर्वजन्तूनां नाम्नामष्टोत्तरशतं। श्रीविठ्ठलस्य देवस्य वाग्मी सिद्धिप्रदं नृणाम् अष्टोत्तरशतस्योक्तं ऋषिभिश्च मनीषिभिः छन्दोऽनुष्टुभो देवता श्रीविठ्ठलपरिकीर्तितः। अत ध्यानम्। ॐ ध्यायेत् श्रीविठ्ठलाख्यं समपदकमलं पद्मपत्रायताक्षं गम्भीरस्निग्धासं कटिनीतकरं नीलमेघावभासं विद्युद्वासो वसानं मणिमयमुकुटं कुण्डलोद्भासिगण्डं मयूरस्रग्विभूषाभयवरसहितं कौस्तुभोद्भासिताङ्गम्। ॐ श्रीं क्लीं ॐ श्रीं क्लीं ॐ श्रीं क्लीं ॐ विठ्ठलः पुण्डरीकाक्षः पुण्डरीकनिवेक्षणः पुण्डरीकाश्रमपदः पुण्डरीकजलाप्लुतः पुण्डरीकक्षेत्रवासः पुण्डरीकवरप्रदः शारदाधिष्ठितद्वारः शरदेन्दुनिवाननः नारदाधिष्ठितद्वारो नारदेश प्रपूजितः भुवनाधीश्वरीद्वारो भुवनाधीश्वरीश्वरः दुर्गाश्रीतोत्तरद्वारो दुर्गमागमसंवृतः क्षुल्लपेशीपिनद्धोरुर्गोपेष्ट्याश्लिष्टजानुकः कटिस्थितकरद्वन्द्वो वरदाभयमुद्रितः त्रेतातोरणपालस्थ त्रिविक्रम इति ऋतः तितर्यः क्षेत्रपोष्वत्थः कोटीश्वरवरप्रदः स एव करवीरस्थो नारीनारायणीति च नीरासङ्गमसंस्तश्च सैकतः प्रतिमार्चितः वेणुनोदनदेवानां मनः श्रवणमङ्गलः देवकन्याकोटिकोटि नीराजितः पदाम्बुजः पद्मतीर्थस्थिताश्वत्थो नरो नारायणो महान् चन्द्रभागासरो नीरे केलिलोलो दिगम्बरः सहसगृधी चित्सौशुचि इति श्रुत्यर्थरूपधृक् ज्योतिर्मयः क्षेत्रवासी सर्वोत्कृष्टत्रयात्मकः स्वकुण्डलप्रतिष्ठाता पञ्चायुधो जलप्रियः क्षेत्रपालोग्रपूजार्थी पार्वतीपतिपूजितः चतुर्मुखस्तुतो विष्णुर्जगन्मोहन रूपधृक् मन्त्राक्षरावलीरत्स्थ कौस्तुभोरस्थलप्रियः स्वमिन्त्रे जीवितजनः सर्वकीर्तनवल्लभः वासुदेवो दयासिन्धुर्गोपी परिवारितः युधिष्ठिरः तारातिर्मुक्तकेशी वरप्रदः बलदेवोपदेष्टा च रुक्मिणीपुत्रनायकः गुरुपुत्रप्रदो नित्य महिमा भक्तवत्सलः भक्तारिया महादेवो भक्ताभिलषितप्रदः सव्यसाची ब्रह्मविद्या गुरुर्मोहापहारकः
भीमा मार्गप्रदाता च भीमसेनमतानुगः गन्धर्वानुग्रह करो ह्यापराध सहो हरि स्वप्नदर्शी स्वप्नदृश्यो भक्तदुःस्वप्न शान्तिकृत आपात्कालानुपेक्षितान् अपेक्षोपेक्षितो जनेः सत्योपयाचनः सत्यसन्धः सत्याभितारिकः सत्याजानी रमाजानी राधाजानी रथाङ्गभाक् सिञ्चनः क्रीडनो गोपेर्दधिदुग्धापहारकः बोधिन्युत्सवयुक्तार्थः शयनोत्सवभूमिवाक् मार्गशीर्षोत्सवाक्रान्तो वेणुनादपदाङ्कभू दध्यान्नव्यञ्जना भोक्ता दधिभुक्कामपूरकः बिलान्तर्दानसत्केलिर्लोलुपो गोपवल्लभा सखिनेत्रेऽपि दायांशु कोऽहं पृच्छा विशारदः समासमप्रश्नपूर्व मुष्टिर्मुष्टिप्रदर्शिकः कूटलीलासु कुशलः कुटिलालकमण्डितः सारिलीलानुसारी च बाहुक्रीडापरः सदा कर्णाटकीरतिरतो मङ्गलोपवनास्थितः माध्याह्नतीर्थपूरेक्षा विस्मायितः जगत्त्रयः निवारितक्षेत्रविघ्नो दुष्टदुर्बुद्धिभञ्जनः वालुकावृक्षपाषाण पशुपक्षी प्रतिष्ठितः आशुतोषो भक्तवशः पाण्डुरङ्गः सुपावनः पुण्यकीर्ति परब्रह्म ब्रह्मण्य कृष्ण एव च अष्टोत्तरशतं नामं विठ्ठलस्य महात्मनः इति ते कथितं देवी पवित्रं मङ्गलं महत् त्रिकालमेककालं वा यः पठेन्नियतं शुचिः करस्था सिद्धयस्तस्य सत्यं सत्यं वदाम्यहम् अपुत्रो बहुपुत्रः स्यात् अविद्या सर्वविद्यते निर्धनो धनदो नूनं भवेदस्य निषेवणात् अविनाभूतवार्यश्च जितारातिर्निरामयः बहुनोक्तेन किं देवी हरिवल्लभतां यात् श्रुत्वा तन्महदाश्चर्यम् अष्टोत्तरशतं परम् ॐ श्रीसुत उवाच पुनः पुनः प्रणम्येशं पार्वतीवाक्यमब्रवीत् तत्क्षेत्रे वस्तिश्चैव तत्तीर्थस्यावगाहनं तन्मूर्तिदर्शनं चैव तन्नामावलिकीर्तनं देहि मे सर्वदा स्वामिन् एकाग्रमनसा विभो श्रीशङ्कर उवाच तदस्तु तव देवेशि ममाप्येतन्मनीषितम् इत्युक्त्वा प्रययो तस्य निवासं परमादरात् ॐ शान्तिः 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 इति श्री पद्मपुराणे पञ्चषष्टिसहस्रायां संहितायां हररहस्ये उमामहेश्वरसंवादे विठ्ठलनामाष्टोत्तरशतं सम्पूर्णम् ॐ विठ्ठलार्पणमस्तु ज्ञानराजार्पणमस्तु हरिः ॐ तत्सत्।